इति श्रीरामदूत आञ्जनेय स्तोत्रम्। रं रं रक्तवर्णं दिनकरवदनं तीक्ष्णदंष्ट्राकराळम् रं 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 रम्यतेजं किरिसलनगरं कीर्तिपञ्जादिवक्त्रम् रं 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 राजयोगं सकलशुभनिधिं सप्तपेदालपेद्यम् रं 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 राक्षसान्दं सकलतिशयसं रामदूतं नमामि। कं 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 कट्कहस्तं विषज्वरहरणं वेदाङ्गदीपं कं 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 कट्करूपं त्रिभुवननिलयम् देवतासु विरासम् कं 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 कल्पविरुक्षं मणिमयमकुटं मायमाया सुवरूपम् कं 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 कालचक्रं सकलतिशयसं रामदूतं नमामि। इं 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 इन्दिरवन्द्यं जलनिधिकलनं सूमियसां राजललारम् इं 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 स्थितियोगं नदजनसदयम् आर्यपूजार्चिदाङ्गम् इं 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 सिच्युवरूपं सकलदिशयसं रामदूतं नमामि। सं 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 साक्षिपूतं विकसितवदनं पिङ्गलाक्षं सुरक्षम् सं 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 सगीतं सकलमुनिनुदं शास्त्रसम्पत्करीयम् सं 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 सामवेदं निपुणसुललितं नित्यतत्त्वस्वरूपम् सं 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 सावधानं सकलतिशयसं रामदूतं नमामि। हं हं हंसरूपं स्फुटविकटमुखं सूक्ष्म अवदरारम् हं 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 अन्तरात्मं रविशशिनयनं रम्यकम्बीरपीमम् हं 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 अट्टहासं सुरवरनिलयं ऊर्ध्वरोमं कराळम् हं हं हंसं सकलतिशयसं रामदूतं नमामि।